नृत्तावसाने नटराजराजो ननादधक्कं नवपञ्चवारम् उद्धर्तु कामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम्। शास्त्री तृतीयवर्षीयाणां छात्राणां कृते मुख्यविषयत्वेन व्याकरणं, पाणिनीयव्याकरणं। पाणिनीयव्याकरणे षष्ठं पत्रं महाभाष्यं, पातञ्जलमहाभाष्यं। पातञ्जलमहाभाष्ये तत्र प्रथमसेमिस्टरे प्रथमसत्रे वा पञ्चमे सत्रे द्वे आह्निके वर्तेते। तत्र द्वितीयमाह्निकं तृतीयमाह्निकं च। सर्वप्रथमं सम्प्रति द्वितीयाह्निकस्य चर्चां गोष्ठीं वयं कुर्मः। पतञ्जलिना कृतं पातञ्जलं भाषितुं योग्यं भाष्यं वा सूत्रार्थो वर्ण्यते यत्र वाक्ये सूत्रानुसारिभिः स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः। महच्च तद्भाष्यं महाभाष्यं पातञ्जलं च तद्महाभाष्यं पातञ्जलमहाभाष्यं। पातञ्जलमहाभाष्ये द्वितीयम् आह्निकम्, अह्नाकृतम् आह्निकम्। तत्र प्रथमस्य आह्निकं नाम आसीत् पश्पशाह्निकं। पुनः पुनः अतिशयेन स्पर्शते बध्नाति विषयम् इति पश्पशाह्निकम्। द्वितीयाह्निकस्य नामधेयं वर्तते प्रत्याहाराह्निकं। प्रत्याहार्यन्ते संक्षिप्यन्ते वर्णाः अनेन इति प्रत्याहारः। प्रत्याहारान् तत्र व्याकरणे 240 प्रत्याहाराः दृग्गोचराः भवन्ति अथवा 240 प्रत्याहाराः सन्ति। अतः अस्मिन् शिवसूत्रजालस्य एव चर्चा वर्तते। तत्र प्रथमं सूत्रम् अयुण इति सूत्रस्य इति अक्षरसमाम्नायिके प्रथमस्य सूत्रस्य चर्चां वयं कुर्मः। स्वाभाविकं यत् इदं भाष्यं वर्तते, पतञ्जलिः एव मनसि प्रश्नं करोति स एव प्रश्नान् समादधाति। तत्र अयुण स्वाभाविकं कि अत्र नैके सन्देहाः मनसि सूत्रम् इदं दृष्ट्वा नैके प्रश्नाः उद्भवन्ति। शुद्धिभाष्ये तत्र यणादेशो भवति, अत्र कथं न भवति, अत्र कथं न भवति। अतः इत्थं नैके प्रश्नाः अत्र सन्ति। द्वितीयमाह्निकम् पातञ्जलमहाभाष्यं, पातञ्जलं च महाभाष्यं, पातञ्जलमहाभाष्यं द्वितीयमाह्निकं। द्वितीयाह्निके अयुण। अत्र अकारिकार्यो स्थाने सर्वप्रथमम् आदिगुणः इत्यनेन गुणो कथं न भवति। इ उ तत्र इकारस्य स्थाने यकारः यणादेशो कथं न भवति। इत्थं नैके प्रश्नाः भवन्ति। तेषां सर्वेषां प्रश्नानां समाधानं स्वयमेव भगवान् पतञ्जलिः ददाति, प्रश्नान् समादधाति। तत्र अयुण अत्र कथयति विचारेन्दु लघुसिद्धान्तकौमुद्यां पञ्च अभ्यन्तरप्रयत्नाः सन्ति वर्तन्ते। भट्टोजीदीक्षितेन शिष्येन पञ्चमः अभ्यन्तरप्रयत्नाः कृताः। गुरुणा नाम भट्टोजीदीक्षितेन सिद्धान्तकौमुद्यां 4 अभ्यन्तरप्रयत्नाः कृताः। कथं गुरुः भवति, शिष्यः भवति। कदापि शिष्यः गुरुम् अपाकर्तुं न शक्नोति।
गुरुः सर्वदा गुरुः भवति। भारयुक्तः ज्ञानभारयुक्तः सदा भारवान् एव भवति। शिष्यः सदा सर्वदा शिष्यः भवति। अतः अत्र अकारस्य द्वौ प्रकारौ वर्तते, विवृताकारः, संवृताकारः। संवृताकारः चेत् ह्रस्वस्य प्रक्रियायां संवृतं, विवृताकारे संवृतकारे सति विवृतकारः अकारः संवृतकारः अकारः कुत्र वर्तते? इति अन्तिमं सूत्रमस्ति अष्टाध्याय्या सूत्राष्टाध्याय्या। अत्र कथं दीर्घो न जातः गुणं बाधित्वा? अयम् अकारः विवृतः अस्ति, अयम् अकारः संवृतः अस्ति। अतः सवर्णसंज्ञा अनयोः न भवति। असवर्णत्वात् अत्र अकर्षवणे दीर्घः इति दीर्घो न भवति। अतः अत्र कथयति अयिकुन् इति सूत्रे कः अकारः? विवृतवान् विवृतः अकारः वा संवृतः अकारः इति प्रश्नो भवति। अतः अत्र प्रथमं सूत्रं वर्तते अकारस्य विवृतोपदेशः आकारग्रहणार्थः। इत्थं 22 सूत्राणि सन्ति। एतानि सूत्राणि कात्यायनेन कृतानि सन्ति। 5,000,000 सूत्राणि महाभाष्ये वर्तन्ते। इत्थं कुत्रचित् मया पठितम्। अतः अयुन् इति सूत्रे महाभाष्ये 22 वार्तिकानि सन्ति। तत्र मनसि प्रश्नो भवति, अयम् अकारः विवृतो भवेत् वा संवृतः? विवृतः अस्ति तर्हि संवृतः नास्ति, संवृतः अस्ति तर्हि विवृतः नास्ति। नैकविधः अत्र भेदो भवति। अतः पतञ्जलिः स्वयमेव कथयति अकारस्य विवृतोपदेशः कर्तव्यः प्रथमम् आकारग्रहणार्थः। संवृतोपदेशश्चेत् दीर्घ आकारस्य ग्रहणं संवृतोपदेशः कदाचिदपि कर्तुं न शक्नोति। प्रक्रियादशायां तु विवृतमेव यथा लिखितम् आगतम्। अतः अत्र कथयति अकारः अयुन् इति अकारः विवृतः वर्तते। कथं? सवर्णग्रहणार्थः। केवलं वार्तिकमेव जानन्तु सर्वे। वार्तिकस्य अर्थः आगतः, तर्हि अधः यद् लिखितं वर्तते तत्सर्वम् अस्य वार्तिकस्य व्याख्या वर्तते। अत्र कथयति अकारस्य विवृतोपदेशः कर्तव्यः। किं प्रयोजनं? तर्हि कथयति आकारग्रहणार्थः। अकारः सवर्णग्रहणेन आकारमपि यथा गृह्णीयात्, तथा स्वयमेव कथयति सवर्णग्रहणेन अकारः आकारं गृह्णीयात्। किं च कारणं न गृह्णीयात्? तर्हि कथयति विवृतवान् अकारः वा संवृतवान् अकारः आकारस्य ग्रहणं कर्तुं कथं न शक्नोति? तर्हि कथयति विवारभेदात्। किं च विवारभेदात्? विवारः स एव प्रयत्नः। किमुच्यते विवारभेदात्? विवारभेदात् आभ्यन्तरभेदः। कथम् आभ्यन्तरभेदः? अत्र कालभेदोऽपि वर्तते। अ इ अ एकः द्वौ वा त्रयः क्षणाः गच्छन्ति उच्चारणानन्तरम्। अतः कालभेदोऽपि वर्तते। अतः कथयति यथा हि अयं विवारभिन्नः आभ्यन्तरप्रयत्नः भिन्नः वर्तते, तथैव कालभिन्नोऽपि वर्तते। सत्यमेव एतद् वक्ष्यति, नाम कथयिष्यति कुत्र तुल्यस्य प्रयत्नं सवर्णम् इत्यत्र आस्यं नाम मुखम्। आस्यग्रहणस्य प्रयोजनं यत् कथयति आस्ये नाम मुखे येषां नाम वर्णानां तुल्यो देशः प्रयत्नश्च ते सर्वे वर्णाः परस्परं सवर्णसंज्ञां प्राप्नुवन्ति। तेषां वर्णानां सवर्णसंज्ञा
तथा तुल्यदेशः तुल्यं स्थानं इति द्विविधयुक्तानां सर्वेषां सर्वे वर्णाः सवर्णसंज्ञाः भवन्ति तथैव कथयति बाह्यश्च पुनः आस्यात् कालः आस्यात् नाम बहिर्वर्तते कथं क्रिया एव कालः वर्तते तेन स्यादेव कालभिन्नस्य ग्रहणं न पुनर्विवारभिन्नस्य इत्थं स्वयमेव कथयति किं पुनः इदं विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायते स्वयमेव प्रश्नं करोतु विवृतपदस्य एव अन्वाख्यानं कथं भवन्तः कुर्वन्ति आहोषित अथवा संवृतस्य उपदिश्यमानस्य विवृतपदेशः कथं न उद्यते न कथ्यते तर्हि कथयति विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायते विवृतोपदेशः मया उक्तः अतः कथम् अकारस्य विवृतोपदेशः आकारग्रहणार्थः अतः कथयति विवृतोपदेशस्य प्रयोजनम् अन्वाख्यायते कथं ज्ञायते अयं विवृतः अयमस्ति वा संवृतः नास्ति कोऽपि भेदः अयमपि अकारः सोऽपि अकारः किन्तु एकम् अकारं विवृतं स्वीकुर्वन्तु एकं संवृतं स्वीकुर्वन्तु नास्ति अन्यत् अयं रक्तः नास्ति अयं श्वेतः नास्ति श्वेतः वर्णयुक्तः यः वर्णः अकारः वर्तते सः विवृतः यः कृष्णवर्णयुक्तः यः अकारः वर्तते सः संवृतः इत्थं किमपि नास्ति એટલા માટે ખબર પડે કયો અકાર આ આકાર વિરુદ્ધ છે કે આકાર વિરુદ્ધ છે આના માટે કોઈ નિર્દેશ નથી ગમે તે એક અકારને વિરુદ્ધ માનો એકને સંવૃત માનો કારણ કે છેલ્લું સૂત્ર છે આ જે 3996 સૂત્ર છે એમાં 3996 સૂત્ર છે 3 અ એટલા માટે કહે છે કે કથમ જ્ઞાયતે યદયમ અ ઇતિ અકારસ્ય વિરુદ્ધસ્ય સંવૃતતા પ્રત્યાપત્તિમ શાસ્તિ ઇતિ કથમ જ્ઞાયતે તર્हि કથયતિ ન એતદસ્તિ જ્ઞાપકમ ઇદં જ્ઞાપકમ નાસ્તિ સંવૃતાर्थं વિરુદ્ધોપદેશः ન કર્તવ્યः अस्ति अन्यत् एतस्य वचने प्रयोजनं किं तर्हि कथयति अतिखट्वः खट्वाम् अतिक्रान्तः अतिखट्वः अतिमालः मालाम् अतिक्रान्तः अत्यादयः क्रान्ताद्यर्थे द्वितीयः इत्यनेन समासो भविष्यति इत्यत्र आन्तर्यतः विवृतस्य विवृतः प्राप्नोति स्वयमेव प्रश्नं करोति अतः कथयति आकारस्य स्थाने अकारो भवति आकारस्य स्थाने अकारो भवति कथं कीदृशः आकारः विवृतः अतः अकारः विवृतः भवेत् इति कथयति संवृतः स्यात् इति एवं अर्थाप्रत्यापत्ति न एतदस्ति नैव लोके न च वेदे अकारः विवृतः अस्ति तर्हि कथयति अकारः लोकेऽपि न वर्तते वेदेऽपि न वर्तते कः तर्हि वर्तते संवृतः अतः अयं प्रश्नः अत्रैव प्रश्नमिमम् अत्रैव स्थापयति स्वयं कथयति यः अस्ति सः भविष्यति जे हसे ते थसे तत् एतत् प्रत्यापत्ति वचनं ज्ञापकमेव भविष्यति आ जे आपत्ति वचन जे छे ते ज्ञापकं भविष्यति विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायते अतः कथयति स्वयं किं कथयति तर्हि कथयति विवृतस्य उपदिश्यमानस्य विवृतस्य प्रयोजनम् अन्वाख्यायते कथम् अकारः विवृतः कुतः विवृतः अकारः पाणिनिना कथम् उपदिष्टः अकारस्य विवृतोपदेशः कथं कृतः इति कथयति तर्हि कथयति कः पुनः अत्र विशेषः विवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायेत संवृतस्य उपदिश्यमानस्य प्रयोजनम् अन्वाख्यायेत वा विवृतस्य विवृतोपदेशश्च उद्येत तर्हि कथयति न कश्चित् खलु विशेषः
इदं सर्वं आहो पुरुषिका मात्रम् अहो अहं पुरुषः इति अहो पुरुषः अहो अहं पुरुषः इति अहो पुरुषः मयूरवंशकादयस्ते इत्यनेन समासो भवति तस्य भावः आहो पुरुषः व आहो पुरुषिका भवान् आह संवृतस्य उपदिश्यमानस्य विवृतोपदेशश्च बुध्यते वयं तु ब्रूमः विवृतस्य उपदिश्यमानस्य प्रयोजनमन्वाख्याय ध्यायते प्रथमं वाक्यं समाप्तं द्वितीयं वाक्यमस्ति तस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः एकस्मिन् स्थाने विवृतं चेत् उपदिशेत् स एव विवृतोपदेशः अकारः आकारस्य ग्रहणं कर्तुं शक्नोति तस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः कर्तव्यः कथं श्रवणग्रहणार्थम् इदमेव वाक्यं द्वितीयमस्ति तस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः श्रवणग्रहणार्थः तस्य एतस्य अक्षरसमाम्नायिकस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः कर्तव्यः तस्य अकारस्य विवृतोपदेशात् अन्यत्रापि अन्यत्र नाम किं तर्हि आगमिष्यति अन्यस्मिन् धातुषु प्रातिपदिकेषु इत्थमायस्य विवृतोपदेशः किं कथं विवृतोपदेशः तर्हि श्रवणग्रहणात् अस्यैव वार्तिकस्य भाष्यं वर्तते तस्य एतस्य अक्षरसमाम्नायिकस्य विवृतोपदेशात् अन्यत्रापि विवृतोपदेशः कर्तव्यः अन्यत्र विवृतोपदेशः कर्तव्यः इति स्वयमेव कथयति क्व अन्यत्र कुत्र विवृतोपदेशः कर्तव्यः तर्हि कथयति धातु प्रातिपदिक प्रत्यय निपातस्थस्य धातुस्थस्य प्रातिपदिकस्थस्य प्रत्ययस्थस्य निपातस्थस्य यः अकारस्य विवृतोपदेशः कर्तव्यः तर्हि कथयति किं प्रयोजनं सवर्णग्रहणार्थः अक्षरसमाम्नायिकेन अस्य ग्रहणं यथा स्यात् किंच कारणं न स्यात् तर्हि कथयति विवादभेदार्थं प्रयत्नभेदात् तर्हि आचार्य प्रवृत्ति ज्ञापयति आचार्यः यत् कार्यं दृष्ट्वा प्रवर्तते सा आचार्यस्य प्रवृत्तिः ज्ञापयति भवति अक्षरसमाम्नायिकेन धात्वादिष्ठस्य नाम धातु प्रातिपदिक प्रत्यय निपातस्थस्य ग्रहणमिति यदयम् अकः सवर्णे दीर्घः इति सूत्रे प्रत्याहारे अकः सवर्णं अकः ग्रहणं करोति अयमेव अप्रत्याहारः ज्ञापयति यत् सवर्णानां बोधको भवेत् कथं कृत्वा ज्ञापकं नै द्वयोः अक्षरसमाम्नायिकयोः युगपत् समवस्थानम् अस्ति एकस्यैव वर्णस्य अयम् अकारः विवृतितम् इत्थं नास्ति युगपत् एकस्मिन्नेव काले समवस्थानं नास्ति तर्हि कथयति न एतदस्ति ज्ञापकम् अस्ति हि अन्यत् एतस्य वचने प्रयोजनं तर्हि स्वयमेव कथयति अस्य प्रयोजनम् अस्य कार्यम् अन्यत् वर्तते किं तर्हि यस्य अक्षरसमाम्नायिकेन ग्रहणमस्ति तदर्थम् एतस्य यथा खट्वाढकं मालाढकम् इत्थमपि भवितुमर्हति खट्वा अग्रे आढकम् आकार आकारयोः स्थाने गुणो भवति आकार आकारयोः स्थाने आकार गुणो भवति अतः अत्र एकः आकारः विवृतः एकः आकारः संवृतः इत्थं न स्यात् भवतु नाम आकारः कदापि संवृतो भवितुं न अर्हति सति प्रयोजने न व्यापकं भवति कस्यापि प्रयोजनं वर्तते कस्यापि सूत्रस्य वर्णस्य जनस्य च
व्यर्थम यदा गच्छति तदा व्यर्थम गत्वा ज्ञापकं करोति। तस्मात् विवृतोपदेशः कर्तव्यः। कः एषः यत्नः च उद्यते, कः एषः यत्नः भवते क्रियते विवृतोपदेश नाम, तर्हि कथयति विवृतो वा उपदिश्येत संवृतो वा। अकारस्य विवृतोपदेशः कर्तव्यः वा संवृतोपदेशः। कः अन्यत्र कः नु अत्र विशेषः स एव सर्वः एवं अर्थो यत्नः क्रियते यानि एतानि प्रातिपदिकानि अग्रहणानि तेषाम् अग्रहणानि यानि एतानि प्रातिपदिकानि सन्ति तेषाम् एतेन अभ्युपायेन उपदेशः उद्यते तद्गुरु भवति। तस्मात् वक्तव्यं धात्वादिस्थस्य विवृतः इति। इत्थं द्वितीयं वार्तिकं समाप्नोति। तृतीयं वार्तिकमस्ति दीर्घकृतवचने च संवृतनिवृत्त्यर्थः। दीर्घकृतवचने च संवृतनिवृत्त्यर्थः। दीर्घः आकारः संवृतो न भवेत्। प्लुताकारः संवृतो न भवेत्। संवृतनिवृत्त्यर्थं कुत्र दीर्घे प्लुते दीर्घवचने वा प्लुतवचने च निवृत्त्यर्थं यथा व्याख्यानं करोति। दीर्घप्लुतवचने च संवृतनिवृत्त्यर्थो न संवृतनिवृत्त्यर्थः विवृतोपदेशः कर्तव्यः। कथं तत् दीर्घप्लुतः उत्तरं ददाति। दीर्घप्लुतौ संवृतो मा भूतामिति। दीर्घः संवृतो न भवेत् मा भूत्। प्लुताकारः संवृतः मा भूत् तदर्थम्। वृक्षाभ्यां देवदत्ता इति नैव तर्हि कथयति नैव लोके न च वेदे दीर्घप्लुतौ संवृतो स्तः तौ तर्हि विवृतौ वर्तते अन्ते च कथयति यः स्तः तौ भविष्यतः। तदनन्तरं चतुर्थं वाक्यमस्ति स्थाने प्रकल्पयेत् एतौ अनुस्वारो यथा यः। स्थानीय आदेशः यदा सुधीयलोपास्य यकारः आदेशः वर्तते ईकारः स्थानी। अतः स्थानिनः कल्पनां वयं कुर्मः। यथा संवृतः स्थानी संवृतौ दीर्घौ प्लुतौ प्रकल्पयेत् अनुस्वारो यथा यणम्। कथं यत् अनुस्वारः यकारस्य ततः